महाकाव्यम द्वितीयः सर्गः। यहाँ उपजाति छंद है। अथ प्रजानाम् अधिपः प्रभाते जाया प्रतिग्राहितगन्धमाल्यां वनाय पीतप्रतिबद्धवत्सां यशोधनो धेनुमृषेर्मुमोच तस्याः खुरन्यास पवित्रपांसुम् अपांसुलानां धुरिकीर्तनीया मार्गं मनुष्येश्वरधर्मपत्नी श्रुतेरिवार्थं स्मृतिरन्वगच्छत् निवर्त्य राजा दयितां दयालुस्तां सौरभेयीं सुरभिर्यशोभिः पयोधरीभूतचतुस्समुद्रां जुगोपगोरूपधरामिवोर्वीं व्रतायतेनानुचरेण धेनोर्न्यषेधिशेषोऽप्यनुयायी वर्गः न चान्यतस्तस्य शरीररक्षा स्ववीर्यगुप्ता हि मनोः प्रसूतिः आस्वादवद्भिः कवलैस्त्रीणानां कण्डूयनैर्दंशनिवारणैश्च अव्याहतैः स्वैरगतैः स तस्याः सम्राट् समाराधनतत्परोऽभूत् स्थितस्थिताम् उच्चलितः प्रयातां निषेदुषीम् आसनबन्धधीरः जलाभिलाषी जलमाददानां छायेव तां भूपतिरन्वगच्छत् सन्न्यस्तचिह्नामपि राजलक्ष्मीं तेजो विशेषानुमितां दधानः आसीदनावेशकृतदानराजिरन्तर्मदावस्थ इव द्विपेन्द्रः लताप्रतानोद्ग्रथितैः सकेशैरधिज्य धन्वा विचचारदावं रक्षापदेशान् मुनिहोमधेनोर्वन्यान् विनेष्यन्निव दुष्टसत्त्वान् विसृष्टपार्श्वानुचरस्य तस्य पार्श्वद्रुमाः पाशभृतासमस्य उदीरयामासुरिवोन्मदानाम् आलोकशब्दं वयसां विरावैः मरुत्प्रयुक्ताश्च मरुत्सखाभं तमर्च्यमाराद् अभिवर्तमानम् अवाकिरन् बाललताः प्रसूनैर् आचारलाजैरिव पौरकन्याः धनुर्भृतोऽप्यस्य दयार्द्रभावम् आख्यातमन्तः करणैर्विशङ्कैः विलोकयन्त्यो वपुरापुरक्ष्णां प्रकामविस्तारफलं हरिण्यः सकीचकैर्मारुतपूर्णरन्ध्रैः कूजद्भिरापादितवंशकृत्यं शुश्रावकुञ्जेषु यशस्वमुच्चैरुद्गीयमानं वनदेवताभिः पृक्तस्तुषारैर्गिरिनिर्झराणाम् अनोकहाकम्पितपुष्पगन्धी तमातपक्लान्तमनातपत्रम् आचारपूतं पवनः सिषेवे शशामवृष्ट्यापि विनादवाग्निरासीद्विशेषा फलपुष्पवृद्धिः ऊनं न सत्त्वेष्वधिको बबाधे तस्मिन् वने गोप्तरिगाहमाने सञ्चारपूतानि दिगन्तराणि कृत्वा दिनान्ते निलयाय गन्तुं प्रचक्रमे पल्लवरागताम्रा प्रभापतङ्गस्य मुनेश्च धेनुः तां देवतापेत्रतिथिक्रियार्थाम् अन्वज्ञयौ मध्यमलोकपालः बभौ च सा तेन सतां मतेन श्रद्धेव साक्षाद्विधिनोपपन्ना सपल्वलोत्तीर्णवराहयूथान्यावासवृक्षोन्मुखबर्हिणानि ययौ मृगाध्यासितशाद्वलानि श्यामायमानानि वनानि पश्यन् आपीनभारोद्वहनप्रयत्नाद् गृष्टिर्गुरुत्वाद्वपुषो नरेन्द्रः उभावलञ्चक्रतुरञ्चिताभ्यां तपोवनावृत्तिपथं गताभ्यां
वसिष्ठधेनोरनुयायिनं तम् आवर्तमानं वनितावनान्तात् पपौ निमेषा लसपक्ष्मपङ्क्तिर् उपोषिताभ्यामिव लोचनाभ्याम् पुरस्कृतावर्त्मनि पार्थिवेन प्रत्युद्गता पार्थिवधर्मपत्न्या तदन्तरे सा विरराजधेनुर्दिनक्षपामध्यगतेव सन्ध्या प्रदक्षिणीकृत्य पयस्विनीं तां सुदक्षिणा साक्षतपात्रहस्ता प्रणम्य चानर्च विशालमस्याः शृङ्गान्तरं द्वारमिवार्थसिद्धेः वत्सोत्सुकापि स्तिमिता सपर्यां प्रत्यद्ग्रहीत्सेति ननन्दतुस्तौ भक्त्योपपन्ने सुहितद्विधानां प्रसादचिह्नानि पुरः फलानि गुरोः सदारस्य निपीड्य पादौ समाप्य सान्ध्यं च विधिं दिलीपः दोहावसाने पुनरेव दोग्ध्रीं भेजे भुजोच्छिन्नरिपुर्निषण्णां तामन्तिकन्यास्तबलिप्रदीपाम् अन्वास्य गोप्ता गृहिणी सहायः क्रमेण सुप्ताम् अनुसंविवेश सुप्तोत्थितां प्रातरनूदतिष्ठत् इत्थं व्रतं धारयतः प्रजार्थं समं महिष्या महनीयकीर्तेः सप्तव्यतेयुस्त्रिगुणानि तस्य दीनानि दीनोद्धरणोचितस्य सप्तव्यतेयुस्त्रिगुणानि तस्य दिनानि दीनोद्धरणोचितस्य अन्येद्युरात्मानुचरस्य भावं जिज्ञासमाना मुनिहो मधेनुः गङ्गाप्रपातान्तविरूढशष्पं गौरी गुरोर्गह्वरमाविवेश सा दुष्प्रधर्षा मनसापि हिंस्रैरित्यदृशोभा प्रहिते क्षणेन अलक्षिताभ्युत्पतनो नृपेण प्रसह्य सिंह किल तां चकर्ष तदेयमाक्रन्दितमार्तसाधोर्गुहानिबद्ध प्रतिशब्ददीर्घं रश्मिस्विवादाय नगेन्द्रसक्तां निवर्तयामास नृपस्य दृष्टिं सपाटलायां गवितस्थिवांसं धनुर्धरः केसरिणं ददर्श अधित्यकायामिव धातुमय्यां लोध्रद्रुमं सानुमतः प्रफुल्लं ततो मृगेन्द्रस्य मृगेन्द्रगामी वधाय वध्यस्य शरं शरण्यः जाताभिषङ्गो नृपतिर्निषङ्गात् उद्धर्तुमैच्छत् प्रसभोद्धृतारिः वामेतरस्तास्य करः परहर्तुं नखप्रभाभूषितकङ्कपत्रे सक्ताङ्गुलिः सा यकपुङ्ख एव चित्रार्पितारम्भ इवावतस्थे बाहुप्रतिष्ठम्भविवृद्धमन्युर्अभ्यर्णमागस्कृतमस्पृशद्भिः राजा स्वतेजोभिरदह्यतान्तर्भोगीव मन्त्रौषधिरुद्धवीर्यः तमार्यगृह्यं निगृहीतधेनुर्मनुष्यवाचा मनुवंशकेतुं विस्माययन्वेस्मितमात्मवृत्तौ सिंहोरुसत्वं निजगादसिंहः अलं महीपाल तव श्रमेण प्रयुक्तमप्यस्त्रमितो वृथा स्यात् सपादपोन्मूलनशक्तिरह्नः शिलोच्चये मूर्च्छति मारुतस्य कैलासगौरं वृषमारुरुक्षोः
पादार्पणानुग्रहपूतपृष्ठम् अवेहि मां किं करमष्टमूर्तेः कुम्भोदरं नाम निकुम्भमित्रम् अमुं पुरः पश्यसि देवदारुं पुत्रीकृतोऽसौ वृषभध्वजेन यो हेमकुम्भस्तननिःसृतानां स्कन्दस्य मातुः पयसां रसज्ञः कण्डूयमानेन कटं कदाचित् वन्यद्वीपेनोन्मथिना त्वगस्य अथैनमद्रे स्तनया सुशोच सेनान्यमालीढविमामिवासुरास्त्रैः तदा प्रभृत्येव वनद्वीपानां त्रासार्थमस्मिन्नहमद्रिकुक्षौ व्यापारितशूलभृता विधाय सिंहत्वमङ्कागतसत्त्ववृत्ति तस्यालमेषा क्षुधितस्य तृप्तौ प्रदिष्टकाला परमेश्वरेण उपस्थिताशो णितपारणामे सुरद्विषश्चान्द्रमसि सुधेव सत्वं निवर्तस्व विहाय लज्जां गुरोर्भवान् दर्शितशिष्यभक्तिः शस्त्रेण रक्ष्यं यदशक्य रक्षं न तद्यसः शस्त्रभृतां क्षिणोति इति प्रगल्भं पुरुषाधिराजो मृगाधिराजस्य वचो निशम्य प्रत्याहतास्त्रो गिरिशाप्रभावात् आत्मन्यवज्ञां शिथिलीचकार प्रत्यब्रवीच्चैनमिषो प्रयोगे तत्पूर्वभङ्गे वितथ प्रयत्नः जडीकृतस्त्रम्बकवीक्षणेन वज्रं मुमुक्षन्निव वज्रपाणिः संरुद्धचेष्टस्य मृगेन्द्रकामं हास्यं वचस्तद्यदहं विवक्षुः अन्तर्गतं प्राणभृतां हि वेद सर्वं भवान् भावमतोऽभिधास्ये मान्यः समेस्था वरजङ्गमानां सर्गस्थितिप्रत्यवहारहेतुः गुरोरपीदं धनमाहितग्नेर्नश्यत्पुरस्तात् अनुपेक्षणीयं सत्वं मदीयेन शरीरवृत्तिं देहेन निर्वर्तयितुं प्रसीद दिनावसानोत्सुकबालवत्सा विसृज्यतां धेनुरियं महर्षेः अथान्धकारं गिरिगह्वराणां दंष्ट्रामयूखैः शकलानि कुर्वन् भूयः स भूतेश्वरपार्श्ववर्ती किञ्चिद्विहस्यार्थपतिं बभाषे एकातपत्रं जगतः प्रभुत्वं नवं वयः कान्तमिदं वपुश्च अल्पस्य हेतोर्बहुहातुमिच्छन् विचारमूढाः प्रतिभासि मे त्वं भूतानुकम्पा तव चेदियं गौर एका भवेत् स्वस्तिमति त्वदन्ते जीवन् पुनः स्वदुपप्लवेभ्यः प्रजाः प्रजानाथ पितेव पासि अथैकधेनोरपराधचण्डाद् गुरोः कृशानुप्रतिमाद्बिभेषि शक्योऽस्य मन्युर्भवता विनेतुं गाः कोटिशः स्पर्शयता घटोऽग्निः तद्रक्षकल्याणपरम्पराणां भोक्तारमूर्जस्वलमात्मदेहं महेतलस्पर्शनमात्रभिन्नं ऋद्धं हि राज्यं पदमैन्द्रमाहुः एतावदुक्त्वा विरते मृगेन्द्रे
प्रतिस्वनेनास्य गुहागतेन शिलोच्चयोऽपि क्षितिपालमुच्चैः प्रीत्या तमेवार्थमभाषतेव निशम्य देवानुचरस्य वाचं मनुष्यदेवाः पुनरप्युवाच धेन्वा तदध्यासितकातराक्षा निरीक्ष्यमाणः सुतरां दयालुः क्षतात् किलत्रायत इत्युदग्रः क्षत्रस्य शब्दो भुवनेषु रूढः राज्येन किं तद् विपरीतवृत्तेः प्राणैरुपक्रोशमलीमसैर्वा कथं नु शक्योऽनुनयो महर्षेर्विश्राणनाचान्यपयस्विनीनाम् इमामनूनां सुरभेरवेहि रुद्रौजसा तु प्रहृतं त्वया स्यां सेयं स्वदेहार्पणनिष्क्रियेण न्याय्या मया मोचयितुं भवतः न पारणा स्यात् विहता तवैवं भवेदलुप्तश्च मुनेः क्रियार्थः भवानपीदं परवान वैति महान् हि यत्नस्तव देवदारौ स्थातुं नियोक्तुर्न हि शक्यमग्रे विनाश्य रक्षं स्वयमक्षतेन किमप्यहिंस्यस्तव चेन्मतोऽहं यशश्शरीरे भव मे दयालुः एकान्तविध्वंसिषु मद्विधानं पिण्डेष्वनास्था खलु भौतिकेषु सम्बन्धमाभाषणपूर्वमाहुर्वृत्तः सनौ सङ्गतयोर्वनान्ते तद्भूतनाथानुगनार्हसि त्वं सम्बन्धिनो मे प्रणयं विहन्तुं तथेति गामोक्तवते दिलीपः सद्यः प्रतिष्ठं भविमुक्तबाहुः सन्न्यस्तशस्त्रो हरये स्वदेहम् उपानयत्पिण्डमिवामिशस्य तस्मिन् क्षणे पालयितुः प्रजानाम् उत्पश्यतः सिंहनिपातमुग्रम् अवाङ्मुखस्यो परिपुष्पवृष्टिः पपात विद्याधरहस्तमुक्तान् उत्तिष्ठ वत्सेत्यमृतायमानं वचो निशम्योत्थितमुत्थितः सन् ददर्श राजा जननीमिव स्वां ग्रामग्रतः प्रस्रविणीं नृसिंहं तं विस्मितं धेनुरुवाच साधो मायां मयोद्भाव्य परीक्षितोऽसि ऋषिप्रभावान् मयि नान्तकोऽपि प्रभु प्रहर्तुं किमुतान्यहिंस्राः भक्त्या गुरौ मय्यनुकम्पया च प्रीतास्मि ते पुत्रवरं वृणीष्व न केवलानां पयसां प्रसूतिम् अवेहि मां कामदुघां प्रसन्नां ततः समानितार्थी हस्तौ स्वहस्तार्जितवीरशब्दः वंशस्य कर्ता रमनन्तकीर्तिं सुदक्षिणायां तनयं ययाचे सन्तानकामाय तथेति कामं राज्ञे प्रतिश्रुत्य पयस्विनी सा दुग्ध्वापयःपात्रपुटे मदीयं पुत्रोपभुङ्क्ष्वेति तमादिदेश वत्सस्य होमार्थविधेश्च शेषं गुरोरनुज्ञामधिगम्य मातः ऊधस्य मिच्छामि तवोपभोक्तुं षष्ठांशमुर्व्या इव रक्षितायाः इत्थं क्षितीशे न वसिष्ठधेनुर्विज्ञापिता प्रीततरा बभूव
तदन्विता हैमवता च कुक्षेः प्रत्याययावाश्रममश्रमेण तस्याः प्रसन्नेन्दुमुखप्रसादं गुरुर्नृपाणां गुरवे निवेद्य प्रहर्षचिह्नानुमितं प्रियायै सशंसवाचा पुनरुक्तमेव। सनन्दिनीस्तन्यमनिन्दितात्मा सद्वत्सलो वत्सहुतावशेषं पपौ वसिष्ठेन कृताभ्यनुज्ञः शुभ्रं यशोमूर्तमिवातितृष्णः। प्रातर्यथोक्तव्रतपारणान्ते प्रास्थानिकं स्वास्त्ययनं प्रयुज्य तौ दम्पती स्वां प्रति राजधानीं प्रस्थापयामास वशे वसिष्ठः। प्रदक्षिणीकृत्य हुतं हुताशम् अनन्तरं भर्तुररुन्धतीं च धेनुः सवत्सां च नृपः प्रतस्थे सन्मङ्गलोदग्रतरप्रभावः। श्रोत्राभिराम ध्वनिना रथेन स धर्मपत्नी सहितः सहिष्णुः ययावनुद्धात सुखेन मार्गं स्वेनेव पूर्णेन मनोरथेन। तमाहितौत्सुक्यमदर्शनेन प्रजाः प्रजार्थव्रतकर्षिताङ्गं नेत्रैः पपुस्त्रेप्तिमनाप्नुवद्भिर्नवोदयं नाथमिवौषधीनां। पुरन्दरश्रेः पुरमुत्पताकं प्रविश्य पौरैरभिनन्द्यमानः भुजे भुजङ्गेन्द्रसमानसारे भूयः स भूमेर्दुरमाससञ्ज। अथ नयन समुत्थं ज्योतिरत्रेरिवद्यौः सुरसरिदिवत्तेजो वह्निनिष्ठ्यूतमैशं। नरपतिकुलभूत्यै गर्भमाधत्तराज्ञी गुरुभिरभिनिविष्टं लोकपालानुभावैः। इति रघुवंशस्य द्वितीयः सर्गः समाप्तः।